देवी कवच म्हणून प्रथमम शैलपुत्री कवच is the protection of the mother. प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चंद्रघंटेति कुष्मांडेति चतुर्थकं पंचमं स्कंदमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धदात्री च नवदुर्गा प्रकीर्तिता उत्कान्येतानि नामानि ब्रह्मण्यैव महात्मना अग्निनादयमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयाताः शरणं गतः न तेषां जायते किञ्चित् न शुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं न हि यैस्तु वक्त्या स्मृता नूनं तेषां वृद्धि प्रजायते ये त्वां स्मरन्ति देवेशी रक्षसे तान्न संशया प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रियगजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्या क्रोधसमाकुलः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेवं च कृताविधं त्रिशूलं च शारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानित्थं देवानां च हिताय च नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धिनः प्राच्यां रक्षतु मामैन्द्री अग्नेयामग्निदेवता दक्षिणेवतु वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी चै रक्षेत् वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् ददस्ताद् वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा शवाहना धिया मे चाग्रतः पातु विजया पातु पृष्ठतः अचिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षेद्दुमा मूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भूभ्रमौ रक्षेद् यशस्विनी त्रिनेत्रा च भूर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये रक्षोत्र योद्वारवासिनी कपौलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिःकण्ठे नलिकां नलकूवरी स्कन्दयो खड्गिनी रक्षेत् बाहुमे वजधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीषु च नखाञ्चूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी सनौ रक्षेन्महादेवी मनोक्षोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेन् गुह्यं गुहेश्वरी तथा पूतना कामिका वेड्रं गुरुदे महिषे महिषवासिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जंगे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारधौ सिंही च पादपृष्ठे च तैजसी पादाङ्गुलीषु श्रीरक्षेत् पादादस्थलवासिनी नखान्दष्ट्रा कराली च कैशाश्चैव भोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वं च वागीश्वरी तथा रक्तमज्जावसा मांसान्यस्थि मेधांसि पार्वती अंतराणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखा ज्वालामवेद्या सर्वसन्धिषु
शुक्रम ब्रह्माणि मे रक्षे छायां क्षत्रेश्वरी तथा अहंकारं मनो बुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानौ तथा व्यानामुदानं च समानं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्वं रक्ष सत्वं रजस्तमाश्चैव रक्षे नारायणी सदा आयुरक्षतु वाराहि धर्मं रक्षतु वैष्णवी च कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्षचण्डिके पुत्रां रक्षेत् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं सुपतां रक्षेन्मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीं विजया सर्वदा स्थिता रक्षाहीनां तु रस्थानं वर्जितं कवचेन तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पद्मपदमेकं न गच्छेतु यदीच्छेच्छुभमात्मनः कवचेन्नावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्हलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेष्व पराजितः त्रिलोक्ये तु भवेत् पूजा कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानापि दुर्लभम् यत्पठे यत्प्रयतो नित्यं श्रीसन्ध्यां श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्व पराजितः जीवेद्वर्षशतं साग्रम् अपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लुता विस्फोटकायदः स्थावरं जङ्गमं चैव कृत्रिमं चापि निर्द्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्रातिभूतले भूचरा खेचराश्चैव जलजाश्चोपदोषिका सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबला ग्रहभूता पिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेतालः कुष्माण्डा भैरवायुधः नश्यन्ति दर्शनात् तास्य कवचे हृदि संस्थिते मानोन्नति भवेत् राज्ञस्तेजो वृद्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वां त्वं कवचापुरा यावद्भूमण्डलं दत्ते सशैलवनकाननं तावत् तिष्ठि मेदिन्यां सन्ततिं पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादितः लभते परमं रूपं शिवेन स मोदिते ओम त्वमेव साक्षात् श्री आदिशक्ति श्री माताजी श्री निर्मला देव्यै नमो नमः।